हिरण्यगर्भस्समवर्तदाग्रे भूतस्य जातः पदरेक आसीत् सदाधार पृथिवीं जामदेमाङ्गस्मै देवाय हविषा विधेम यः प्राणतो निमिषतो महित्वैक इन्द्राजाजगतो बभूव य ईशे अस्य द्रुवकस्य दुष्पदः तस्मै देवाय हविषा विधेम य आपदावरदायस्य विश्व उवासने प्रतिशन्यस्य देवाः यस्य छायामृतयस्य मृत्युः कस्मै देवाय हविषा विधेम यस्येमे हिमवन्तो महित्वा यस्य समुद्रको रसजा सहाहु यस्येमा प्रतिशो यस्य बाहो कस्मै देवाय हविषा विधेम यङ्क्रन्दसि अवसातस्तभाने अभ्यैक्षेतां मनसा रेजमाने यत्राधिसूर उदितौ येति कस्मै देवाय हविषा विधेम येन द्यौ रुद्रा पृथिवी च दृढेन सुमस्तभिनय्येन नागः यो अन्तरिक्षे रजसो विमानः कस्मै देवाय हविषा विधेम आपो हयन्महतीर्विश्वमानम् दक्षम् दधाना जलगन्धीरग्निम् ततो देवानान्निरवर्तदासुरेकः कस्मै देवाय हविषा विधेम यश्चिदापो महिना पर्यवश्यद्दक्षम् दधाना जलगन्धीरग्निम् यो देवो देवेष्वधिदेवत्वमावष्वधिदेव एक आसीत् कस्मै देवाय हविषा विधेम ॐ आपूतिमग्निं प्रजुदग्ध स्वाहा मनोमेधामग्निं प्रजुदग्ध स्वाहा चित्तं विज्ञानमग्निं प्रजुदग्ध स्वाहा वाचो विधृतिमग्निं प्रजुदग्ध स्वाहा प्रजापतये मनमे स्वाहा।